दशमस्कन्धः अथ सप्ताशीतितमोऽध्यायः 87th chapter from sloka 14. श्रुतय ऊचुः जय जय जह्यजाम् अजितदोषगृभीतगुणाम् त्वमसि यदात्मना समवरुद्ध समस्तभगः अगजगदोकसामखिल शक्त्यवबोधकते क्वचित जयात्मना चरतोऽनुचरे निगमः बृहदुपलब्धमेतद् अवयन्त्यवशेषतया यत उदयास्तमयं विकृतेर्हृदि वा विकृतात् बृहदुपलब्धमेतद् अवयन्त्यवशेषतया यत उदयास्तमयं विकृतेर्हृदि वा विकृतात् अत ऋषयो ददुस्त्वन्मनोजनाचरितम् कथमयता भवन्ति भुवि दत्तपदानि नृणाम् इति तव सूरयन्त्र्यधिपते किल लोकमलक्षपणकथामृताब्धिम्
तपांसि जगुः किमुत पुनस्वदाम विदुताशय कालगुणाः परम भजन्ति ये पदमजस्त्र सुखानुभवम् इति तव सूरयन्त्र्यधिपते किल लोकमलक्षपणकथामृताब्धिमवगाह्य तपांसि जगुः किमुत पुनस्वदाम विदुदाशय कालगुणाः परम भजन्ति ये पदमजस्त्र सुखानुभवम् धृतय इव शश्वसन्त्य सुभृतो यदि तेनुविधा महदहमादयोण्डमसृजन् यदनुग्रहतः पुरुषविदोन्वयोऽत्र चरमुन्नमयादिषु यः तदसतः परं त्वमतयदेष्ववशेषभृतम् उदरमुपासते य ऋषिवर्त्मसु कूर्पदृशः परिसरपद्धतिं हृदयमारुणयोदहरम् तत उदगादनन्त तव धाम शिरः परमम् पुनरिगयत्समेत्य न पतन्ति कृतान्तमुखे
कृत विचित्र योनिषु विशन्निव हेतुतया दमतश्च कास्य नलवत् स्वकृतानुकृतिः अत वितता स्वमुष्व विततं तव धाम समम् विरजदियोन्वयन्त्यभिविवन्यव एकरसम् प्रकृतपुरेष्वमीश्व बहिरन्तरसंवरण तव पुरुषं वदन्त्य किल शक्तिधृतोंशकृतम् नृगतिं विविच्य कवयो निगमावपनम् भवत उपासतेऽङ्घ्रिमभवं भुवि विश्वसिताः भवगमात्मतत्त्वनिगमाय तवार्ततनोः चरितमहामृताब्धि परिवर्त परिश्रमणाः न परिलशन्ति किञ्चिदपवर्गमपीश्वरते चरण सरोज हंस कुल संग विसृष्ट गृहाः निगमाय त्वदनुपतं कुलायम् इदमात्मसुहृत्प्रियवच्छरति ततोन्मुखे त्वयि हिते
प्रिय आत्मनि च नवतरमन्त्यहो असदुपासनयात्महनो यदनुशया भ्रमन्त्युरुभये कुशरीरभृतः निभृतमरुन्मणोक्ष दृढयोगयुजो हृदयः उपासते तदरयोऽपि ययुस्मरणा औरगेन्द्र भोग भुजदण्ड विषक्त धियो वयमपि ते समदृशोऽङ्घ्रिसरोजसुधाः कैहनु वेद बतावर जन्मलयोग्रसरम् यत उदगादृशयमनुदेवगणा उभये न सन्न च सदुभयं न च कालजवः न तत्र शास्त्रमवकृष्य शयेत यदा जनिम सतः सतो मृतिमुतात्मनि ये च भिदाम् उपनमृतं स्मरन्त्युपदिशन्त त आरुपितैः
गुणमयः पुमानिति भिदायद बोधकृता न ततः परत्र स भवेदवबोधरसे दिव मनस्त्रिवृत्त्वयि विभात्य सदाम् अनुजात् तदभिमृशन्त्यशेषमिदमात्मतयात्मविदः नयि विकृतिं त्यजन्ति कनकस्य ददात्मतया सकृतमनुः प्रविष्टमिदमात्मतया वसितम् तव पर्ये चरन्त्य किल सत्त्वनिकेततया भूतपदाक्रमन्त्य विगणय्य शिरो निऋतेः परिवयसे पशूनिव गिरा विबुधान पितान् त्वयि कृतसौहृदा खलु पुनन्ति न ये विमुखाः त्वमकरणस्वराडखिलकारकशक्तिधरः तव बलिमुद्वहन्ति समदन्त्यजया निमिषाः वर्षभुजो किल क्षितितपेरिव विश्वसृजो
विदधति यत्र ये ध्वति कृता भवतश्चकिताः तिरचिरजातयस्युरजयोऽथ निमित्तयुजो विहर उदीक्षया यदि परस्य विमुक्त ततः परमस्य कश्चिदपरो न परश्च भवेत् दैवापदस्य तव शून्यतुलां दधतः अपरिमिता ध्रुवास्तनुभृतो यदि सर्वगताः तर्हि न शास्यतेति नियमो ध्रुवनेतरथा निचयन्मयं तदविमुच्य नियन्त्री भवेत् सममनुजानतां यदमतं मतदुष्टतया न घटत उद्भवः प्रकृतिपूरुषयोरजयोरुभययुजा भवन्त्य सुभृतो जलबुद्बुदवत् द्वैत इमे ततो विविधनाम गुणैः परमे परित इवार्णवे मधूनि लिल्युरशेषरसाः
दिशु तव मायया भ्रमममीश्ववगत्य भृशम् त्वयि सुधियो भवेदधति भावमनुप्रभवम् तदमनुवर्तत भवभयं तव यद्भ्रुकुटिः सुगति मुहुस्त्रिनेमिरभवच्चरणेषु भयम् विजितऋषिकवायुभिरदान्तमनस्तुरगम् यैगयतन्ति यन्तुमतिलोलमुपायखिदः व्यसनशतान्विता समवहाय गुरोश्चरणम् जैवाजसन्त्यकृतकर्णधरा जलधौ वदनसुतात्मदार धनधामधरासुरतैः सति किं नृणां श्रयत आत्मनि सर्वरसे श्रुति सदजानता मिथुनतोरतये चरता सुखयति कोन्विहस्व विगते स्वनिरस्त भगे भुवि पुरु पुण्यतीर्थ सदनान् ऋषयो विमदाः
तौ तभवत्पदाम्बुजहृदो गविदङ्घ्रिजलाः तदतिसि कृन्मनस्त्वयि आत्मनि नित्यसुखे न पुनरुपासते पुरुषसारहरावसथा सत इदमुत्थितं सदिति चेन्ननु तर्कहतम् विचरति क्वच क्वच वृषान तथो भययुक् हृदये विकल्पयिषितोऽन्ध परम्परया नयति भारती तौरुवृत्तिभिरुक्तजटा न यदिदमग्र आसन भविष्यदतो निधनात् अनुमितमन्तरा त्वयि विभाति मृषैकरसे अत उपमीयते द्रविण जाति विकल्प पथैः वितत मनोविलासमृतम् वितत मनोविलासमृतमित्यवयन्त्यबुधाः तयदजयात्वजात्यजाम् अनुशयीत गुणांश्च जुषन्
भवति स्वरूपतां तदनु मृत्युमुपेत भगः त्वमुत जहासि तामहिरिव त्वजमात भगो महसि महीयसेष्ट गुणितो गुणिते परिमेय भगः यदि न समुद्धरन्ति यतयो हृदि कामजटा अधिगमो सतां हृदि गतो स्मृतकण्ठमणिः अतिकृपयोगिनाम् उभयतोऽप्यसुखं भगवन् अन्नपगतान्तकादरिरूढपदात् भवतः त्वदवगमी न वेति भवदुत्त शुभाशुभयोः गुणविगुणान्वयान्तर्हि देहभृतां च गिरः अनुयुगमन्वहं सगुणगीत परम्परया भृतो यतस्त्वमपवर्गगतिर्मनुजैः युपतय एव तेन ययुरन्तमनन्ततया त्वमपि यदन्तराण्डनिचयाननुसावरणाः कैवरजांसि वान्ति वयस
कविवरदा सह यच्छ्रुतयः प्रतिफलन्त्यतन्निरसनेन भवन्निधनाः श्रीभगवानुवाच इत्येतद्ब्रह्मणः पुत्रा आश्रित्यात्मानुशासनम् तनन्दनमथानर्जुः सिद्धाज्ञात्वात्मनो गतिम् नित्यशेष समाम्नायं पुराणोपनिषद्रसः समुद्रतः पूर्वजातैः व्योमयानैर्महात्मभिः त्वं चैतद्ब्रह्मदायाद श्रद्धयात्मानुशासनम् धारयन् चरगां कामं कामानां भर्जनं नृणाम् शुक उवाच एवं ऋषिनादिष्टं गृहीत्वा श्रद्धयात्मवान् पूर्णश्रुतधरो राजन्नाहवीरव्रतो मुनिः नारद उवाच नमस्तस्मै भगवते कृष्णाय मलकीर्तये यो धत्ते सर्वभूतानामववायोषति कलाः
इत्याद्यं ऋषिमानं यत् शिष्यांश्च महात्मनः ततो गादाश्रमं साक्षात् पितुर्द्वैपायनस्य मे सभाजितो भगवता कृतासन परिग्रहः तस्मै तद्वर्णयामास नारायणमुखाच्छ्रुतम् इत्येतद्वर्णितं राजन्यन्नः पृष्टकृतस्त्वया ब्रह्मण्य निर्देशे निर्गुणेऽपि मनश्चरेत् योत्स्योत्प्रेक्षक आदिमध्य निधने यो अव्यक्त जीवेश्वरो दृष्ट्वेदमनुप्रविश्य ऋषिना चक्रे पुरः शास्तिताः यत्सम्पद्य जहात्य जावनुषयी सुप्तः कुलायं यथा कैवल्य निरस्तयो निमभयं ध्यायेत् अजस्त्रं हरिम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे नारद नारायण संवादे वेदस्तुतिर्नाम सप्ताशीतितमोऽध्यायः। श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे नारद नारायण संवादे श्री हरे नमः श्री हरे नमः श्री हरे नमः गोपिका देवस्मरणं गोविंदा